सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ शं देवी आपो भवन्तु पीतये शंयो क्षुः ॐ श्रोत्रं श्रोत्रम् श्रोत्रम। ॐ नाभिः ॐ स्वः पुनादुकण्ठे ॐ मः पुनात् हृदये ॐ पुनातु नाभ्याम् ॐ तपः अर्णवः ॐ समुद्राधर्नवा दधि संवत्सरो अजायत अहोरात्राणि विदधद् मिषतो वशी ॐ सूर्याचन्द्रमसो धाता यथा पूर्वमकल्पयत् दिवञ्च च पृथिवीं चान्तरिक्षमतो దేవీ రవిష్ఠయ ఆపో భవന്തു పితయే శయ్యో రవీశ్వవంతనః ఓం ప్రాచీ దిగగ్ని రదిపతిరసితో రక్షితా ధిత్యైశవః తేభ్యో నమో దిపదివ్యో నమో రక్ష드리భ్యో నమో హి శుభో నమో హిభ్యో అస్తు योऽस्मां द्विष्टियं वयं विष्मस्तं भोजं वेदद्मः ॐ दक्षिणाधिगिन्द्रोऽधिपति स्थिरश्चिराधिरक्षितापितरयिषवः तेभ्यो नमोऽधिपतिभ्यो नमो रक्षतृभ्यो नम इषुभ्यो णयेभ्यो हस्तु ॐ प्रतीचीदिक्वरुणोऽधिपते प्रधापूरक्षितान्नमिषवः तेभ्यो नमोऽधिपतिभ्यो नमो रक्षतृभ्यो णम इषुभ्यो नमयेभ्यो अस्तु योऽस्मान् द्वेष्टियं वयं ग्रीष्मस्तं भोजम् पति स्वजो रक्षिताशिनि ऋषभः तेभ्यो नमो नमोऽधिपतिभ्यो नमो रक्ष्य त्रिभ्यो नम अस्तु णमयेभ्योऽस्तु योऽस्मान्द्वेष्टियं वयं विष्मस्तं भोजं भे दद्मः ॐ ध्रुवाधिग्विष्णुरधिपति कल्माशिग्रीवो रक्षिताभिरुदैषवः त्रेभ्यो नमोऽधिपतिभ्यो नमो रक्षिभ्यो नम इषुभ्यो नम येभ्यो हस्तु योऽस्मान्द्विष्टियं वयं ग्रीष्मस्तम्भो जम्भे धमः ॐ ऊर्ध्वाधिबृहस्पतिरधिपतिश्मित्रो रक्षिता वरुषमिषवः तेभ्यो नमोधिपतिभ्यो नमो रक्ष्य त्रिभ्यो नम यिषुभ्यो नमयेभ्यो हस्तु योऽस्मान् द्वेष्टियं वयं द्विष्मस्तं वोजं वे दद्मः ॐ बुद्वयं पश्यन्त पश्यन्तवुत्तरं देवं देवत्रासूयमगन्म ज्योतिरुत्तमम्

पुरस्ता शुक्रमु शरत् पश्येम शरदा शतं जीवेम शरदा शतम् शृणुयाम शरदा शतं प्रभ्रवाम शरदा शतम् अधीनाः शरदा शतं भूयश्च शरदा शता ओ सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्वः तत्स पितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्वः तत् स హే రక్షక సచిదానందనందస్వరు నిత్యశుద్ధ బుద్ధముక్తస్వభావ అజ నిరంజన నిరాకారర్వవ్యాపక సర్వాంతర్యామిన్ జగదుపాదక దేవా నీ దివ్యము వరీణ్యమనకు విజ్ఞానస్వరుమును మేము నిత్యము మా హృదయంలో ధ్యానింతుము మాకు ధారణ శక్తి గల గాక మేము ఆ బుద్ధి సహాయమున బ్రహ్మచర్యాది సద్వ్రతములను ఆచరించి విద్యా విజ్ఞానాదులను పొంది పరమసుఖమును అనుభవింతుగాక హే ఈ జపోపాసనాది మోక్షాణే భవేన भवाय च नम शंकराय चामयस्क शिवाय च शिवतराय चो